मीशं सुरेशं ऋषेशं परेशं नटेशं गौरीशं गणेशं भूतेशं महर्षवर्षप्रवर्षं सुशीर्षं नमो हराय च स्वरहराय च पुरहराय च रुद्राय च भद्राय च इन्द्राय च नित्याय च निर्नित्याय च महाप्राणदीपं शिवं शिवं भजे मञ्जुनाथं शिवं शिवं दं दं दडं दं दडं दं दडं दं दट्टादिनादनवताण्डवाडम्बरं भद्दिम्मि तगदिम्मि दिद्दिम्मि दिमि दिम्मि सङ्गीतसाहित्य सुमकमलबम्बरम् ओंकार क्रींकार श्रीकार ऐंकार मन्त्रबीजाक्षरं मञ्जुनाथेश्वरं ऋग्वेदमाद्यं यजुर्वेदवेद्यं सामप्रगीतम् अथर्वप्रभातं पुराणेतिहासप्रसिद्धं विशुद्धं प्रपञ्चैकसूत्रं विबुद्धं सुसिद्धं नकारं मकारं सिकारं वकारं यकारं निराकार साकार सारं महाकालकालं महानीलकण्ठं महानन्दरङ्गं महाट्टाटहासं जटाजूटरङ्गैकगङ्गा सुचित्रं ज्वलद्भुद्ग्रनेत्रं सुमित्रं सुगोत्रं महाकाशभागं महाभानुलिङ्गं महाभद्रुवर्णं प्रवर्णं सौराष्ट्रसुन्दरं सौमनाथेश्वरं श्रीशैलमन्दिरं श्रीमल्लिकार्जुनम् उज्जयिनिपुरमहाकाळेश्वरं वैद्यनाथेश्वरं महाभीमेश्वरं अमरलिङ्गेश्वरं रामलिङ्गेश्वरं काशीविश्वेश्वरं परं कृष्णेश्वरं त्र्यम्बकाधीश्वरं नागलिङ्गेश्वरं लिङ्गात्मकं ज्योतिलिङ्गात्मकं वायुलिङ्गात्मकम् आत्मलिङ्गात्मकम् अखिललिङ्गात्मकम् अग्निसोमात्मकम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अमोघम् अपूर्वम् अनन्तम् अखण्डम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अमोघम् अपूर्वम् अनन्तम् अखण्डम् धर्मस्थाक्षेत्रवरवरं ज्योतिम् धर्मस्थाक्षेत्रवरवरं ज्योतिम् धर्मस्थाक्षेत्रवरवरं ज्योतिम् सोमाय च सौम्याय च भव्याय च भाग्याय च शान्ताय च शौर्याय च योगाय च भोगाय च कालाय च कान्ताय च रम्याय च गम्याय च ईशाय च श्रीशाय च शर्वाय च सर्वाय च థ్యాంక్ యూ సో మచ్ సాయి. ఒకసారి గట్టిగా చప్పట్లు. మా ఓడు అలా రెడీ అవ్వడానికి మినిమం 1 అవర్ పడుతుందండి. అంటే లేడీస్ రెడీ అవుతారు కానీ లేడీ గెటప్ రెడీ అవ్వడం అనేది నాట్ ఈజీ. థ్యాంక్ యూ సో మచ్ సాయి, వండర్ఫుల్ నైస్ పర్ఫార్మెన్స్. థ్యాంక్ యూ సో మచ్. ఎస్ రెడీ మరి మీకోసం కార్యక్రమంలో. ఓకే ఎస్ రెడీ మరి మీ అందరి కోసం పవర్ స్టార్ పవన్ కళ్యాణ్ గారి మెడ్లీ. రెడీయా? డెఫినెట్ గా ఈ సాంగ్ వింటే నాకే కాదు మా వాళ్ళకే కాదు మీకు కూడా ఊపు వచ్చేస్తుంది. ఎస్ పవన్ కళ్యాణ్ ట్రావెలింగ్ సాంగ్ అని ఉంటుంది, అందులో మన దగ్గర ఉందా బ్రో? సాంగ్ ప్లే చేయండి. రెడీ?